व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटितरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सर्वे सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अतीतदिने विकृतार्थेन चापि नार्थः दोष एव एतस्याः परिभाषायाः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति गामादाग्रहणेषु अविशेषः इति। एतद् भाष्यं तत्र अतिदिने व्याख्यातम् आसीत्। यतो हि लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषायाः दादा ग्वदाप् इति विषये चेत् स्वीक्रियते तर्हि अनेकेऽम्भूताः धातवः यत् आत्वे सति तस्य दारूपे यथा देङ् इति धातुः वर्तते एवं रूपेण अन्ये धातवः वर्तन्ते। धेट् धातुः भवति तत्र एतेषां घुसंज्ञा न भवितुमर्हेत्। अतः अत्र दाग्रहणेपि अविशेषः भवति, अर्थात् समेषां दारूपाणां तत्र ग्रहणं भवति। एवं रूपेण गा धातुः वर्तते। तत्र गा धातुः तत्र एकः तत्र स्वतन्त्रः गा धातुः वर्तते। अपरश्च इणोगालुङ् इति सूत्रेण अत्र यत्र इणः स्थाने ग इति आदेशः भवति सोऽपि धातुः तेन रूपेण गृह्यते चेत् अत्र लक्षणप्रतिपदोक्त इति परिभाषा अत्र आश्रयणं स्यात्। तर्हि इणादेशः यः गा वर्तते धातुः तस्य ग्रहणं न भवेत्, यतो हि सः लक्षणेन निर्वृत्तः भवति सः। एवमेव धा धातु विषये धेड् धातोः देङ् धातोः अनयोः ग्रहणम् अत्र न स्यात्। एवं तत्र मा धातुः, तत्र मा माने इति धातुः वर्तते, मेङ् इति धातुः वर्तते, उभयोऽत्र ग्रहणं भवति। तेन अत्र लक्षणप्रतिपदोक्तपरिभाषाश्रयणे दोषः, अतएव अत्र कथनं वर्तते दोषः एव एतस्याः परिभाषायाः लक्षणप्रतिपदोक्तो प्रतिपदोक्तस्य ग्रहणम् इत्यस्य अत्र आश्रयणे दोषः, अतः एतस्य आश्रयणमत्र न करणीयम्। एवं अत्र प्रतिपादितं वर्तते। अतएव भाष्यकारः प्रतिपादयति यत्र गा मादा ग्रहणेषु अविशेषः, अर्थात् लाक्षणिकस्यापि तत्र गा धातोः मा धातोः दा धातोः ग्रहणं भवति, प्रतिपदोक्तस्यापि गा धातोः मा धातोः दा धातोः ग्रहणं भवति इति भाष्यकारेण प्रतिपादितम्। तो एवं एतत् सर्वम् अत्र समाहितं भवति। पुनः अत्र कश्चन तर्कः एवं भूतः नास्ति यस्य समाधानं स्यात् इति कृत्वा भाष्यकारः अन्यम् एव विषयम् उपस्थाय तस्य व्याख्यानं विदधाति। स च विचारः वर्तते समान शब्द प्रतिषेधः। समान शब्द प्रतिषेधः इत्यस्य किं तात्पर्यम्? समान शब्दानां प्रतिषेधो वक्तव्यः। प्रणिधारयति प्रणिधारयति दाधा घुसंज्ञा भवन्ति इति घुसंज्ञा प्राप्नोति। समान शब्दानां समानानुपूर्विकानां प्रतिषेधः वक्तव्यः। यत्र दा इत्यस्य अनुपूर्वे दकारोत्तरम् आकारत्वम्, एवं धा इत्यस्य अनुपूर्वे धकारोत्तर आकारत्वम्। तो सा आनुपूर्वी यत्र अन्यस्मिन् कस्मिंश्चित् शब्दे वर्तते धातौ वर्तते तस्य ग्रहणमत्र न भवतु,
भूसंज्ञार्थम इति विचारः। तो समान शब्दानां प्रतिषेधो वक्तव्यः यथा प्रणिधारयति। अत्र द्रि धातुः वर्तते यस्य तत्र णिच् प्रत्यये कृते सति प्रणिधारयति इति भवति। एवं रूपेण ध्री धातुः वर्तते तस्यापि णिच् प्रत्यये कृते सति प्रणिधारयति अत्र इति भवति। अत्र घूसंज्ञायाः निषेधात् अत्र प्रणिघटकस्य नकारस्य घूमास्था इति सूत्रेण णत्वम् अत्र न भवति इति तत्र तात्पर्यम्। तो अत्र दृङ् धातोः धृट् धातोः धृङ् धातोः णिचि वृद्धौ आकारे कृते सति दाधौ इति शब्दौ संपद्येते तौ अर्थवन्तौ अपि वर्तेते। यतो हि रेफम् आदाय तस्य अर्थवत्ता वर्तते। तो अर्थवत्वात् अत्र अर्थवतोः धा एतयोः ग्रहणं भवति। तस्मात् हेतु एते अनयोरपि ग्रहणं स्यात्। अतः अर्थवन्तौ एतौ वर्तेते। पश्चात् तु रपरत्वं क्रियमाणम् आगमभूतत्वात् अन्यत्वं न करोति। अर्थात् आगमस्य ग्रहण तत्र आगमिग्रहणेन आगमस्यापि ग्रहणं भवति इति कृत्वा अत्र कश्चन दोषः न भवति इति मत्वा अयं प्रश्नः उपस्थापितः। एतस्य आक्षेपस्य भाष्यकारः वार्तिककारस्य उभौ अपि समाधानं कथयतः समान शब्दा प्रतिषेध अर्थवत् ग्रहणात्। अर्थात समान शब्द से प्रतिषेध विषये तत्र कस्यचित् अन्यस्य वाक्यस्य परिकल्पनं तत्र उचितं नास्ति। यतो हि अर्थवतोः एव दाधा धात्वोः ग्रहणं भवति इति कृत्वा अनया परिभाषयैव समाधानं भविष्यति। अर्थवत् ग्रहणेन अनर्थकस्य ग्रहणं तदर्थं समान शब्द प्रतिषेधः एवं रूपः तत्र वाक्य विशेषः नैव करणीयः। समान शब्दानाम् अप्रतिषेधः अप्रतिषेधः नाम न प्रतिषेधः अप्रतिषेधः एवं तत्र तस्य स्वरूपं नास्ति। अपि तु अनर्थकः प्रतिषेधः इति अप्रतिषेधः। अ इति तत्र अनर्थके अर्थे वर्तते। यद्यपि तत्र अ इति तत्र अनर्थकार्थः कथम अकारः तत्र न स्यात् इत्यपि प्रश्नः भवितुमर्हति। तत्र अकारः यः वर्तते यद्यत् तस्य निषेधार्थः एव अस्ति किन्तु अप्रतिषेधः अर्थात् न प्रतिषेधः एतस्य फलितार्थः अनर्थकः प्रतिषेधः। अर्थात प्रतिषेध से तत्र आवश्यकता एव नास्ति। अतएव तत्र अनर्थकः प्रतिषेध अप्रतिषेधः एवं रूपेण भाष्यकारेण तत्र अप्रतिषेधः इत्यस्य एतद् व्याख्यानं विहितं वर्तते। प्रश्नः भवति भवतु नाम प्रतिषेधः मास्तु एतद् वचनं प्रतिषेधाय न भवतु किन्तु प्रणिधारयति इत्यत्र अर्थवतोः धारूपस्य अनयोः कथं भूसंज्ञायाः प्रतिषेधः स्यात्। भूसंज्ञा तु स्यादेव अत्र। तदा उच्यते अर्थवत् ग्रहणात्। अर्थवतोः दाधोर्ग्रहणं न चैतौ अर्थवन्तौ। अत्र अर्थवत् ग्रहणात् इत्युक्तं वर्तते। पूर्वं तत्र एतस्य अर्थवत्ता अनयोः तत्र प्रदीपकारेण यथा कथञ्चित् प्रतिपादिता वर्तते। स एव प्रदीपकारः एतस्मिन् विषये किमपि नूतनं वक्ति। किं वक्ति सः? अर्थवत् ग्रहणे नानर्थकस्य इत्यस्य अर्थस्य स्वरूपैतेन ज्ञापितत्वात्। अर्थात् स्वरूपं शब्दस्य शब्दसंज्ञा इति सूत्रेण अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इयं परिभाषा तत्र ज्ञाप्यते। तत्र अतएव अत्र तस्य ज्ञापितत्वात् उरणरप्रः इति सूत्रेण यत्र अण् विधानं भवति तत्र सः अणरपरः सन् प्रवर्तते।
वृद्धि क्रियमाणा तत्र रपरा भवति एवं रूपेण गुणे सति तत्र रपरः एवं तत्र वृद्धि क्रियमाणेपि तत्र अणरपरत्वेन प्रवर्तते तेन दार इति रूपं धार इति रूपं जायते। तर्हि अर्थवत्ता दार इत्यत्र वर्तते धार इत्यत्र वर्तते। तद् घटके द इति मात्रे दा मात्रे धा मात्रे नास्ति। अतः अर्थवत्वाभावात् अत्र स्वतः एव दादा गोदापि इति सूत्रस्य प्रवृत्तिः न स्यात्। फलतः समान शब्द प्रतिषेधः इति वाक्यं निषेधाय न करणीयम् इति एतस्य तात्पर्यम् आयाति। एवमेव अत्र विचारः घुसंज्ञायां सत्याम् अत्र णत्वं स्यात् प्रणीत्यत्र निघटकस्य तत्र नकारस्य अथवा अत्र घुसंज्ञायां जातायामपि कश्चन दोषः नास्ति। कथं भाष्यकारः तत्र वार्तिककारः प्रतिपादयति अनुपसर्गाद् वा इति कथनस्य तात्पर्यं किमस्ति। कथम् अत्र विकल्पः उपस्थापितः भाष्यकारेण कात्यायनेन च अत्र उच्यते। वस्तुतः प्रणिधारयति प्रणिधारित्यत्र दाधा इत्यनयोः घुसंज्ञायां सत्याम् अत्र णत्वं स्यात् तत्र णत्ववारणमेव अपेक्षितं वर्तते। यदा णत्वं प्रकारान्तरेण बाध्यते तर्हि घुसंज्ञायां जातायामपि कश्चन दोषः न भवति इति मत्वा अत्र विचारः भवति अनुपसर्गाद्वा अथवा यत् क्रियायुक्ताः प्रादयः तं प्रति गत्युपसर्गसंज्ञा भवन्ति न चैतौ दाधौ प्रति क्रियायोगः। अत्र कथं वक्ति दाधौ प्रति क्रियायोगः नास्ति। यतो हि प्रणिधारयति प्रणिधारयति इत्यत्र तु दाधा इति वर्तते। तद्युक्ता एव तद्युक्तौ एव एतौ उपसर्गौ भवतः प्रणि इति। तर्हि कथं दाधा इत्यनयोः अत्र योगः नास्ति। एतस्य तात्पर्यम् इत्थं वर्तते यत् यादृशं धातुस्वरूपम् आदाय दा इत्यस्य धा इत्यस्य घुसंज्ञा क्रियते तादृशं धातुस्वरूपं नास्ति। अपितु धारि इति स्वरूपं वर्तते दारि इति स्वरूपं वर्तते धातोः तद्घटकस्य दा इति भागस्य धा इति भागस्य धातुत्वाभावात् तत्र क्रियायो तत्र उपसर्गयोः प्रणि इत्यनयोः तत्र धातोः योगः नास्ति। अस्माद्हेतोः तत्र उपसर्गत्वमेव नास्ति। अतएव अत्र घुसंज्ञायाः अभावात् अथवा तत्र उपसर्गत्वाभावात् तं प्रति अत्र णत्वं न भवति गुमास्ता इत्यादि सूत्रेण। एवमेव तत्र अत्र विचारः भवति अभ्युपगमस्य घुसंज्ञायां दोषं परिहरति इति प्रदीपः व्याख्याति। घुसंज्ञापेक्षा यस्य उपसर्गत्वं तस्मात् परस्य नेधौ परतः णत्व नेघौ परतः णत्वं विधीयते। अर्थात घुसंज्ञापेक्षा यस्य उपसर्गत्वं वर्तते तस्मात् परस्य नेः घुसंज्ञके धातौ परतः णत्वं विधीयते। अत्र दाधापेक्षया तत्र प्रशब्दस्य उपसर्गत्वं नास्ति, किन्तु दारि धारि शब्दापेक्षया तत्र उपसर्गत्वं विद्यते।
फलतः अत्र णत्वस्य प्राप्तिरेव नास्ति। प्राप्तौ सत्यां निषेधः यदा प्राप्तिरेव नास्ति तर्हि निषेधस्य वैफल्यं स्वतः एव वर्तते इति कृत्वा समानशब्दप्रतिषेधः इत्यस्य वाक्यस्य आवश्यकता नास्ति। अत्र पुनः विचारयति भवतु नाम अत्र भवतः यत् प्रतिपादनं वर्तते तत्तर्कसङ्गतं प्रतीयते, किन्तु अन्यत्र दोषः आयाति। कुत्र? प्रणिदापयति प्रणिधापयति। अत्रापि धातुत्वं तत्र दापि इति वर्तते, धापि इति वर्तते। तद् घटकस्य द इत्यत्र धा इत्यत्र नास्ति। फलतः अत्रापि प्रणि घटकस्य नकारस्य णत्वं न स्यात् उक्तरीत्यैव। तर्हि कथम् अत्र विचारः स्यात्? तदा उच्यते अत्र एवं नास्ति। यतोहि यदा दा धातोः णिच् भवति तो णिचः विधानात् पूर्वमेव दा इति धातोः धा इति धातोः दादा गोदापि सूत्रेण भूसंज्ञा भवति। अनन्तरं यदा पुक् भवति पुगागमः णिच् प्रत्यये सति तदापि पूर्व पुकागमे सति अपि अर्थवत्ता दाका द घटके दा इति रूपे धातौ धा इति रूपे धातौ अस्तेव अर्थवत्ता। फलतः अत्र यद्यपि तत्र समुदायस्य अर्थवत्वात् पकारः तस्य अवयवः वर्तते, अतः पुकि कृते सति पकारान्तः अर्थवान् भवति, केवल दा अर्थवान् न भवति। अतः पुगन्तस्यैव पुगन्तं प्रत्येव उपसर्गत्वं प्रनि इति भवति, न केवलं दा मात्रं प्रति एवं रूपेण कश्चन तर्कः भवितुम् अर्हति। तदा उच्यते नवा अर्थवतो ह्यागमः तद्गुणीभूतः तद्ग्रहेण गृह्यते यथान्यत्र। अत्र भाष्यकारः प्रतिपादयति एतद्वार्तिकमपि व्याख्याति नवा एष दोषः, अर्थात् पूर्वदत्तः यः दोषः स अत्र न भवति। किं कारणम्? अर्थवतः आगमः तद्गुणीभूतः तद्ग्रहेणेन गृह्यते। अर्थवतः आगमः एतस्य किं तात्पर्यम्? एतस्य तात्पर्यं भवति यतः यः अर्थवान् शब्दः वर्तते तस्मात् विहितः यः आगमः सः आगमः तद्गुणीभूतः इत्यस्य तात्पर्यं भवति शास्त्रेण तद अवयवत्वेन बोधितः अर्थवत् ग्रहेणेन गृह्यते। या अर्थवान् दकारः वर्तते, दा वर्तते, धा वर्तते, तद्ग्रहेणेन तस्यापि ग्रहणं भवति। अत्रापि एवमेव वर्तते। अत्र यः दा इति धातुः भवति, धा इति धातुः भवति, एतौ उभौ अपि धातु अर्थवन्तौ भवतः, तस्मात् पुक् भवति। तो पुक् सति तत्र तद्विशिष्टस्य अर्थवतः दा धातोश्च ग्रहणं भवति इति समाधानं वर्तते। तेन अत्र दोषः न भवति, किन्तु तत्र तथा नास्ति। तत्र ध्री इति स्वरूपं वर्तते। णिचि सति वृद्धौ सत्यां तत्र धार इति भवति। तत्र दा इति यत् स्वरूपं वर्तते, धा इति स्वरूपं वर्तते, तत् अर्थवत् नास्ति इति कृत्वा तयोः तत्र भूसंज्ञा न भवति। अत्र तु भवति, अत्र कश्चन दोषः न भवति। अतएव क्व अन्यत्र पूर्वं यथान्यत्र तद् यथा अन्यत्रापि अर्थवतः आगमः अर्थवत् ग्रहणेन गृह्यते। उदाहरणत्वेन भाष्यकारः अत्र प्रदर्शयति यत् अन्यत्रापि अर्थवतः आगमः अर्थवत् ग्रहणेन गृह्यते। क्व अन्यत्र? लविता चिकीर्षिता। अत्र लूय छेदने धातुः वर्तते।
चिक्रीकरणे धातुः वर्तते अथवा अत्र चिकीर्ष इति धातुः भवति। सनद्यन्ता धातवः इति सूत्रेण तद् धातुसंज्ञा जायते। चिकीर्ष इत्यस्य कर्तुम् इच्छति चिकीर्ष्यति। तत्र चिकीर्ष धातोः त्रिच प्रत्यय कृते चिकीर्षिता इति भवति। एवं तत्र लविता इत्यत्रापि लुञ् छेदने धातोः त्रिच प्रत्यय इडागमे गुणे अवादेशे लविता इति चिकीर्षिता इति भवति। अत्र लविता इति गुणरूपः आगमः भवति। अनन्तरं तत्र अवादेशः जायते। चिकीर्षित इत्यत्रापि तत्र चिकीर्ष तत्र सघटकः आकारः तस्य लोपः भवति। एवं रूपेण अत्र उभयोः सत्त्वात् उभयोपि धातुत्वेन ग्रहणं भवति। तत्र लव इति समुदायस्य चिकीर्ष इति समुदायस्य धातुत्वेन ग्रहणं भवति। तथैव यतोहि अत्र लु इति अर्थवान् तस्य स्थाने तत्र यः गुणरूपः आदेशः भवति, अत्र लोपरूपः यः आदेशः भवति तस्यापि तद्विशिष्टस्य अत्र ग्रहणं भवति। एवमेव तत्र अत्रापि प्रणिदापयति प्रणिधापयति इत्यत्र धा धातुः अर्थवान् वर्तते। तस्मात् विहितः यः पुक् वर्तते तो तत्र दाधा धातोः दा इति रूपे धा इति रूपे यदा घुसंज्ञा भवति, घुसंज्ञायां जातायां पश्चात् उत्पन्न यः पुगागमः, तो पुगागमे सत्यपि तत्र घुसंज्ञा व्यवहारः यः धा धातौ वर्तते तस्य हानिर्न जायते। अतः पुगागमे सति अपि तत्र घुसंज्ञकत्वेन उभयोः ग्रहणं जायते एवं किन्तु यत्र अनर्थकं यस्य स्वरूपं वर्तते तस्य आगमे सति तस्य स्वरूपस्य हानिर्भवति। तत्र तादृशः व्यवहारः न जायते। अत्र ध्री इत्यत्र वृद्धौ सत्यां रेफे आकाराकार्यो वृद्धिगुणा इत्यादादौ सर्वं कृतेपि तत्र दा इति रूपस्य व्यवहारः धा इति रूपस्य व्यवहारः तत्र न वर्तते। अतः अर्थवत्वाभावात् प्रणिधारयत्यत्र दा इत्यस्य धा इत्यस्य अर्थवत्वेन ग्रहणं न भवति। एवं रूपेण अत्र कश्चन विचारः भगवतः भाष्यकारेण अत्र प्रदत्तः वर्तते। अत्र पुनः अपि भवतु नाम तत्र आगमे ग्रहणेन आगम विशिष्टस्य अपि ग्रहणं भवति इति रूपेण समाधानं कृतं वर्तते। तेन प्रणिधापयति प्रणिधापयति तत्र दोषः न जायते। किन्तु वैयाकरणमते शब्दाः नित्याः सन्ति। आगमो नाम अपूर्ववर्ण उपजनम। तो यदा अपूर्ववर्णस्य उपजनं भवति तदा तत्र शब्दस्य नित्यत्वहानिः स्यात्। शब्दस्य नित्यत्वहानिः स्यात्। यतोहि नित्येषु शब्देषु तत्र किमपि न भवति। नित्येषु शब्देषु कूटस्थैः अविचारिभिः भवितव्यम् अनपायोपजन विकारिभिः। भाष्यकारः बहुत्र इत्थं प्रतिपादितवान् यत् कूटस्थः कथं भवति, कूटस्थैः अविचालिभिः वर्णैः भवितव्यम्। कूटस्थैः अर्थात् तद् एकस्थाने एव तेषां स्वरूपं भवति। एवमेव अविचालिभिः तत्र तेषाम् इतस्ततः गमनं न भवति। एवमेव अनपायोपजन विकारिभिः न च तत्र अपायः भवति, न तत्र वृद्धिर्भवति, न च तत्र विकारः भवति। एवं रूपेण तत्र नित्येषु शब्देषु वर्णाः भवन्ति। यः आगमः भवति तदा सः कीदृशः? आगमश्च नाम अपूर्वः शब्दोपजनः। अर्थात अपूर्वः शब्दः प्रतिपाद्यते तत्र। यथा अत्र दा धातुः वर्तते
नीचि सति पुकि पुगागमे सति तो पुग इत्यत्र पकारस्य तत्र उपजनं भवति। तो अत्र तत्र आगमः नाम अपूर्वः शब्दोपजनः। तो अपूर्वस्य शब्दस्य उपजने सति अत्र किं स्यात्? अत्र वर्ण शब्दस्य नित्यतायाः हानिः स्यात्। सच हानिः यदा स्यात् तदा अस्माकं यः सिद्धान्तः सर्वे शब्दाः नित्याः तस्य सिद्धान्तस्य भङ्गापत्तिः स्यात्। अत्र पुनः एकः आक्षेपः भवति भाष्यकारस्य, अथ युक्तं यत् नित्येषु शब्देषु आदेशाः स्युः। भवतु नाम तत्र आगमे सति शब्द नित्यत्वहानि, तर्हि आदेशः अस्माभिः स्वीक्रियते। यतो हि नित्येषु शब्देषु आदेशः तत्र भवितुमर्हति। तो अत्र आदेशः चेत् भवितुमर्हेत् तर्हि कथं नित्यत्वहानिर्न जायते? तदा उच्यते एतस्मिन् विषये कारणमित्थमस्ति। तत्र भाष्यकारः समादधाति, बाढं युक्तं शब्दान्तरैः इह भावितव्यं तत्र शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिर्युक्ता। अर्थात एतस्य किं तात्पर्यम्? तात्पर्यम् इत्थं वर्तते, अत्र स्थान शब्दस्य यः अर्थः सः निवृत्तवाची स्थान शब्दास्त्र नास्ति, अपि तु प्रसंगवाची वर्तते। तत्र प्रसंगः भवति, प्रनिदायि इति प्रसंगे प्रनिदापि इति भवति। एवं रूपेण तत्र स्थान्यादेशभावः अत्र भवति। एवं तो शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिः भवितुमर्हति। अस्माद्धेतु अत्र नित्यता हानिः न स्यात्। तो एवमेव यतो हि षष्ठीय स्थाने योग इति सूत्रे स्थानेन्तरतमः इति सूत्रे च स्थान शब्दः यथा अस्माभिः पूर्वमुक्तो निवृत्तवाची नास्ति, अपि तु प्रसंगवाची वर्तते। तो प्रसंगः तथा भवितुमर्हति, यतो अत्र बुद्धिः क्रियते तादृशं। कैयटः अतएव वदति, प्रयोगे नित्याः शब्दाः विद्युन्मज्जन निमज्जन द्वारेण प्रतिपाद्यन्ते। तत्र बुद्धेः क्वचित् तत्र उन्मज्जनं भवति, क्वचित् निमज्जनं भवति। अर्थात एकस्याः बुद्धेः प्रसंगे अपरा बुद्धि भवति। तर्हि बुद्धेः तथा संभवे तत्र नित्यत्वहानि शब्दानां भवति। एवमेव आदेश विषये आगम विषये अपि तथैव। आदेश विषये तथा अस्त्येव, परन्तु आगम विषये तत् आगमाः अपि आदेशरूपाः एव भवन्ति। अनागमकानां स्थाने सागमका बुद्धिर्भवति इति भाष्यकारः प्रतिपादयति। आदेशास्तर्हि मे भविष्यन्ति अनागमकानां सागमकाः। यदा अत्र सनधन अच्युतः गमो ह्रस्वादजङ्गमो नित्यं सूत्रेण अत्र नुडागमः भवति। तो तत्रापि इयमेव बुद्धि जायते। सन अच्युतः इति प्रसंगे सन्नच्युतः इति बुद्धि करणीया एवं रूपेण समाधानं भवति। अत्र प्रश्नः भवति, एवं भूतः कश्चन सूत्रविशेषः नास्ति यः तत्र अनागमकानां स्थाने सागमकाः भवन्ति इत्येवं रूपेण तत्र तादृशः व्यवहारः स्यात्। तर्हि एवं भूतः व्यवहारः कथं भवितुमर्हति इति प्रश्नः। एतस्य समाधानं भवति। अतः भाष्यकारः अपि तथैव पृच्छति, तत् कथम्, अर्थात एवं भूतः स्थान्यादेश भावः कथं सम्पद्यते। भाष्यकारः सम्यक् प्रतिपादयति। एषा तु अस्माकं परिपाटी विद्यते शब्दानां नित्यवादिनां
तत्र सिद्धान्ते सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः एकदेशविकारे नित्यत्वं नोपपद्यते। तो सर्वे सर्वपदादेशाः, तत्र सर्वपदादेशाः सर्वे वर्तन्ते कस्य मते? दाक्षीपुत्रस्य पाणिनेः मते। पाणिनिमते वर्तते इत्यर्थः। पाणिनेः मते वर्तते अर्थात सर्वेषां मतेन वर्तते तथा। यतो हि एकदेशविकारे नित्यत्वं नोपपद्यते। केवलम् एकदेशस्य विकारे सति अर्थात तत्र तादृशी बुद्धौ सत्यां तत्र नित्यत्वहानि न भवति इत्यर्थः। तो एवं रूपेण समाधानम् अत्र जातं। तो इत्थम् अत्र समाधानं जातं यत् प्रणिदापयति इत्यत्र दोषः न भवति। यतो हि अर्थवतः धातोः दा धातोः अर्थवतः धातोः दा धातोः तत्र पुगागमः भवति। तो दा इति तत्र अवस्थायां धा इत्यवस्थायां घूसंज्ञा या संजाता सा घूसंज्ञा पुकी सत्यपि न निवर्तते। अतः तत्र अर्थवतः यः आगमः सः आगमः आगमग्रहणेन तद्विशिष्टस्य ग्रहणं भवति। तद्ग्राहकेण शास्त्रेण सोऽपि तद्रूपेण बोध्यते। किन्तु यः अनर्थकं यस्वरूपं कस्यचित् वर्तते तस्मात् भीतः यागमः तस्य ग्रहणं न भविष्यति। अतएव अत्र प्रणिधारयति प्रणिधारयति इत्यत्र तत्र रेः विशिष्टस्य दा इत्यस्य धा इत्यस्य घुसंज्ञा नैव जायते। एवं रूपेण समाधानम् अत्र कृतं वर्तते। अनन्तरं तत्र भिन्नः विचारः आयाति। कः विचारः? दीङ्गः प्रतिषेधः स्थाघोरित्वे। एवं तत्र दीङ्गः प्रतिषेधः स्थाघोरित्वे वक्तव्यः। अर्थात दीङ् धातुः वर्तते। तो दीङ् धातुः तत्र स्थाघोरिच्च इति सूत्रेण इत्व विधान विषये अत्र घुसंज्ञायाः प्रतिषेधः कथनीयः। अत्र उपादास्तास्य स्वरः शिक्षकस्य इति अत्र वाक्यं वर्तते। तो उपादास्त इत्यत्र दा इत्यस्य अत्र घुसंज्ञा न भवति। घुसंज्ञायाः अभावे स्थाघोरिच्च इति सूत्रेण अत्र इत्थं न भवति चेत् अत्र दीङ्गः आत्वे सति उपादास्त इत्यत्र दा घटकस्य आकारस्य तत्र दा इत्यस्य घुसंज्ञा स्यात्। तर्हि घुसंज्ञायां जातायां स्थाघोरिच्च इति सूत्रेण ईत्वं स्यात्। तर्हि अत्र अनर्थकः स्यात्, स्वरूपस्य हानिः स्यात्। एतदर्थम् अत्र दीङ्गः प्रतिषेधः अस्थाघोरिच्चे इति विषये वार्तिककारः कथयति। अत्र आक्षेपं प्रत्यपि आक्षेपः भवति। कुतः पुनः अयं दोषः जायते? किं प्रकृतिग्रहणात् आहोषित रूपग्रहणात्। अर्थात अत्र दा इति प्रकृतिः गृह्यते अथवा दा इति रूपं गृह्यते दादागदाप्ति सूत्रे। तेन अत्र दोषः भवति। अर्थात दा रूपा या प्रकृतिः तस्य ग्रहणे विषये अयं दोषः उपस्थापितः भवति। आहोषित दा इति स्वरूपस्य ग्रहणे विषये अयं दोषः उपस्थितः भवति इति प्रश्नः भवति। अत्र समाधानं क्रियते रूपग्रहणात् इत्याह। अर्थात दा इति रूपस्य ग्रहणे विषये तत्र दोषः वर्तते। इह खलु प्रकृतिग्रहणात् दोषो जायते उपदिदीशते। अत्र सनिमीमा घूरभलव इति सूत्रेण अत्र एचः अत्र आत्मविधानात् दी शब्द एव दा प्रकृतिः इति अत्र दोषः वर्तते। तत्र उच्यते नैष दोषः, दा प्रकृतिरित्युच्यते। अर्थात दा इति स्वरूपं न गृह्यते, अपि दा प्रकृतिः गृह्यते। न चेयं दा प्रकृतिः। अत्र दिङ् इत्यत्र या दा वर्तते सा दा प्रकृतिर्नास्ति। तर्हि के सन्ति दा प्रकृतयः? तो आकारान्तानाम् एजन्ताः प्रकृतयः।
ये आकारान्तः शब्दाः सन्ति, धातवः सन्ति, तेषां प्रकृतयः एजन्ताः धातवः वर्तन्ते। एजन्तानाम् ईकारान्तः प्रकृतिः, ये एजन्ताः सन्ति तेषां प्रकृतिः ईकारान्तः, अर्थात् ईकारस्य स्थाने गुणादिकृते सति तत्र एकारः भवति। तो आकारान्तानाम् एजन्ताः प्रकृतयः, यतो हि तत्र आदेच उपदेशेषिति सूत्रेण एचः तत्र आत्वं जायते। एजन्तानाम् ईकारान्तः प्रकृते तो गुणे कृते सति तत्र ईकारः भवति इति कृत्वा तादृशः व्यवहारः न च प्रकृतिः प्रकृतिग्रहणेन गृह्यते। तो प्रकृतेः प्रकृतिः प्रकृतिग्रहणेन न गृह्यते, अर्थात आकारान्तानां ग्रहणे एजन्तानां ग्रहणं न भवति। एकारान्ताः एवं तत्र तो आकारान्तानां प्रकृतिः एजन्ताः, एजन्तानां प्रकृतिः ईकारान्तः, तो प्रकृति प्रकृतयः भवन्ति ईकारान्ताः। तो तेषां प्रकृतिग्रहणेन आकारान्तग्रहणेन प्रकृति प्रकृतिः ईकारान्तानां ग्रहणं न भवति इत्यर्थः। एवं तर्हि किं करणीयम्? अत्र प्रतिषेधः स्वीकरणीयः वा न वा स्वीकरणीयः इति विचारः जायते। तर्हि भाष्यकारः अतएव कथयति स तर्हि प्रतिषेधः वक्तव्यः, भाष्यकारः कथयति न वक्तव्यः। तर्हि यदा न स्यात् तर्हि भूसंज्ञाः वारणं कथं स्यात्? भूसंज्ञा कस्मान् न भवति? उच्यते सन्निपातलक्षणो विधिर्निमित्तं तद्विघातस्य इत्येयं या परिभाषा वर्तते तया परिभाषया अत्र निषेधः जायते। अत्र सन्निपातः नाम सम्बन्धः। कथं सम्बन्धः भवति? कथं सम्बन्धस्य विघातः वर्तते? अत्र उच्यते अत्र अकित्वसन्निपातेन आत्वं क्रियते। यत्र अकित्वस्य सन्निपातः भवति तदा आत्वं भवति। यदि चात्र घुसंज्ञा स्यात् अस्थाघोरिच्य इति कित्वं स्यात् इति अकित्वस्य अत्र व्याघातः स्यात्। इति घुसंज्ञां प्रति अत्र आकारः नैव आत्मानं दर्शयतीति घुसंज्ञा न प्रवर्तते। एवं रूपेण अत्र सन्निपातलक्षणं भवति। तो सत्सन्निपातलक्षणः विधिः भूसंज्ञा विधिः तत्र आत्मसन्निपातस्य अकित्वसन्निपातस्य अकित्वसन्निपातेन आत्मं भवति, तस्य आत्मविघातकं न भवति। एवं रूपेण अत्र विचारः कश्चन कृतः। अत्र केचन भिन्नतया अपि विचारयन्ति। ते कथयन्ति दीङ्घः धातोः त्रिचि आत्वे कृते भूसंज्ञा भवत्येव प्रणिदाता इति णत्वं भवति, अतएव वार्तिककारेण स्थाघोरिच इति विषय विशेषः निर्दिष्टः एवं रूपेण केचन प्रतिपादयन्ति। अन्ये तावत् कथयन्ति निर्देशे एव एजन्तानाम् अनुकरणानाम् आत्मकृते दाण दाय धायां चैकशेषे द्वन्द्वे दाधा इति निर्देशात् दीङ्गो नास्ति इति प्राप्तिः। अर्थात् दादा वदाप इत्यत्र दाण दाय धाय एतेषां तत्र एकशेषे कृते दाधा इति रूपं तत्र निष्पद्यते। अत्र दीङ्गः प्रवेशः एव नास्ति, अतएव एतस्य ग्रहणं न भवति। तो एतत् सर्वमपि यद् व्याख्यानं जायते तत्र वस्तुतः अन्ये तु केचित् इति कथनात् अपव्याख्यानं वर्तते। यतो हि भाष्यकारेण वार्तिककारेण च यः विषयः उपस्थापितः वर्तते तस्य तस्मात् विरोधः स्यात् इति कृत्वा अयं विषयः न स्वीकृते, अपि तु भाष्यकारेण यत् समाधानम् अत्र दत्तं सन्निपातलक्षणविरहितं तद्विघातस्य तया रीत्यैव अत्र समाधानं स्वीकरणीयं, तदेव तर्कसङ्गतं वर्तते। अन्यत् सर्वं तत् तर्कसङ्गतं नास्ति, अप्रामाणिकं च वर्तते। तो एवं रूपेण कश्चन विचारः अत्र सञ्जातः। अग्रे अत्र विचारः भवति दादा घ्वदाप इत्यत्र अदाप इति निषेध विषये। किमर्थम् अयं निषेधः प्रवर्तितः वर्तते? तत्र वार्तिककारः वार्तिकम् उपस्थापयति दाप प्रतिषेधे न दैपी अनेजन्तत्वात्।
अर्थात दादाव गदाप इत्यत्र यह दाप प्रतिषेधः वर्तते, सह प्रतिषेधः तत्र दाप विषये वर्तते, दैप विषये न स्यात्। कथं? दैप इति तत्र एजन्तं नास्ति, एजन्तः एवं धातुः नास्ति। दाप प्रतिषेधे दैव प्रतिषेधः न प्राप्नोति, अवदातं मुखम् अत्र न भविष्यति। प्रश्नः भवति ननु च आत्वे कृते भविष्यति। तत्र दैप इत्यत्र दै घटकस्य ऐकारस्य यदा आत्वं स्यात् तर्हि दापित रूपं स्यादेव। तो अत्र ननु च आत्वे कृते भविष्यति, आत्वे कृते दापित रूपं भविष्यति। तदा उच्यते तद्धि आत्वं न प्राप्नोति। अत्र आत्वमेव न भवति। कथम आत्मा न भवति? यतो हि आत्मविधायकं यत् सूत्रं वर्तते आदि च उपदेशे सिति। तो अत्र तु एजन्तत्वमेव नास्ति, कथम अत्र आत्वं स्यात्? अतएव भाष्यकारः प्रतिवादी तद्धि आत्वं न प्राप्नोति। किं कारणम्? अनेजन्तत्वात्। भाष्यकारः अत्र समादधाति सिद्धम अनुबन्धस्य अनेकन्तत्वात्। तात्पर्यं किम्? नानुबन्ध कृतम् अनेजन्तत्वम् इति तात्पर्यम्। तो तत्र सिद्धम अनुबन्धस्य अनेकान्तत्वात्, अर्थात अनुबन्धाः अनेकान्ताः भवन्ति, अर्थात स्वघटकस्य अनवयवाः भवन्ति। यस्मात् ते अनुबन्धाः वर्तन्ते तस्य समुदायस्य ते अवयवाः न भवन्ति इत्यर्थः। तो दैप इत्यत्र यः पकारः सः अनुबन्धः वर्तते इति कृत्वा तत्र तस्य अवयवत्वाभावात् दै इत्यत्र ऐ इति एजन्तत्वेन गृह्यते, फलतः तत्र आत्वं स्यात् इत्यर्थः। सिद्धमेतत् कथम्? अनुबन्धस्य अनेकन्तत्वात् अनेकान्ता हि अनुबन्धाः एवं रूपेण अत्र प्रतिपादितवान् भाष्यकारः। तो पकार सत्वेपि एजन्तत्वात् अत्र आत्वं भविष्यति, अतः तत्रापि भूसंज्ञासात् तदर्थम् अत्र विचारः क्रियते इत्यर्थः। भाष्यकारः तत्र समादधाति भिन्नरीत्या पित प्रतिषेधात् वा अथवा दाधा घ्वपित इति वक्ष्यामि। अर्थात दाधा गदाप इति सूत्रस्य स्वरूपं वयं स्वीकुर्मः। दाधा घ्वपित इति तच्च अवश्यं वक्तव्यम्। तो अदाविहिति उच्यमाने इह प्रसजेत् प्रणिदापयति। अदाप इति स्वरूपं स्वीक्रियते चेत् तो यत्र दा धातुः वर्तते णिचि कृते सति पुगागवे तस्यापि प्रणिदापयति, यत्र दापीत रूपं जायते। फलतः अत्रापि भूसंज्ञायाः निषेधः स्यात् अदापीति। तस्य वारणं कथं स्यात्? अतः दाधा घ्वपित् इत्युच्यते। दैप इत्यत्र पकारस्य संज्ञायाः सत्वात् तत्र पित्वं जर्तते। धा धातोः दा धातोः इत्यत्र तु पकारस्य संज्ञा नास्ति, अतः अत्र अपित्वं वर्तते। अनयोः घुसंज्ञा स्यात्, दैप इत्यस्य घुसंज्ञा न स्यात्। एवं तत्र स्वीक्रियते। अत्रोच्यते शक्यं तावत् अनेन अदापि इति ब्रुवता वान्तस्य प्रतिषेधो विज्ञातुम्। अत्र उच्यते शक्यं तावत् अनेन अदापि इति ब्रुवता। यतो हि तत्र सूत्रकारेण तत्र दाधा वदाप अदाप इति यत् कथितं वर्तते तत्र दाप धातुः दैप इति धातुः। तो अत्र वस्तुतः पकारः नास्ति, बकारः वर्तते। कैयटः कथयति दाप दैपौ धातुषु बान्तौ पठितव्यौ, पकारान्तौ पठितव्यौ इत्यर्थः। एवं दादा घ्व तत्र यदा बकारान्तः पठ्यते तदा हानिर्न स्यात्। तत्र उच्यते यदा दादा दाधा घ्वपित् इति सूत्रं पठ्यते तत्र एकः दोषः। कः दोषः? सूत्रं तर्हि विद्यते,
सूत्रस्य स्वरूपं दाधा घ्वदाप् इति वर्तते। भवान् दाधा घ्वपित् इति सूत्रस्य स्वरूपं स्वीकृतवान्, तर्हि सूत्रभेदः स्यात्। तत्र भाष्यकारः तत्र समादधाति, अस्तु तावत् यथा न्यासमेव अस्तु सूत्रम्। तत्र उच्यते ननु चोक्तं दाप् प्रतिषेधो न दैपि, यत् पूर्वम् उक्तम् एतस्य स्थानं कथं स्यात्। भाष्यकारः तत्र सिद्धान्तमतम् उपस्थापयति, सिद्धम् अनुबन्धस्य अनेकान्तत्वात्। तदेव तत्र पूर्वमुचितं यत् अनुबन्धाः अनेकान्तः इति कृत्वा अत्र पकारस्य सत्त्वेपि तत्र एजन्तत्वं भवति यदि पकारः अनुबन्धः जायते, तदा उच्यते भवतु नाम अत्र कश्चन दोषः नास्ति अनेकान्तत्वपक्षे। किन्तु यदा एकान्तपक्षः यः वर्तते, अनुबन्धः एकान्तः, तत्र तु अवयत्वं तत्र स्यादेव। तर्हि पकारान्तत्वात् एजन्तत्वाभावात् कथम् आत्मं तत्र स्यात् इति प्रश्नः। उच्यते एकान्तेषु च न दोषः, एकान्तेषु तद्दोषः नास्ति। कथम्? आत्ते कृते भविष्यति, अर्थात आत्ते कृते सत्येव तत्र स्वरूपं प्राप्यते, अर्हि तत्र कश्चन दोषः नास्ति। ननु चोक्तं तद्धि आत्मं न प्राप्नोति, किं कारणम्? अनेजन्तत्वात्। यतो हि तत्र उक्तं वर्तते आत्ममेव न प्राप्नोति अनेजन्तत्वात्। कथं भवान् कथयति यत् आत्मे कृते भविष्यति? अत्र भाष्यकारः समाधाति पकार लोपे कृते भविष्यति इत्यर्थः। अर्थात पकार एकान्तत्व पक्षे पकार लोपे कृते सति तत्र एजन्तत्वात् तत्र आत्मं स्यात् इति तात्पर्यम्। तदा उच्यते भवतु नाम पकारी संज्ञायां जातायां तत्र एजन्तत्वात् तत्र तु आत्मं भवितुमर्हति, किन्तु तत्र दाप् इति स्वरूपसिद्धि कथं स्यात्? ननु हि अयं तदा दाप् भवति, दाप् न भवति। उच्यते भूतपूर्वगत्या भविष्यति। भूतपूर्वगत्या अर्थात तत्र भूतपूर्वगत्या तत्र पकारमादाय सांप्रतिकं तत्र आत्ममादाय तत्र दाप् इति स्वरूपं निश्चीयते, तदा अदाप् इति निषेधः भविष्यति। फलतः अत्र भूसंज्ञा दैप धातोः अथ च तत्र दाप धातोः न भविष्यति इत्यर्थः। अत्र उच्यते एतच्चात्र युक्तं यत् सर्वेषु एव सानुबन्धग्रहणेषु भूतपूर्वगतिर्विज्ञायते, अनैमित्तिकः हि अनुबन्धलोपः तावत्येव भवति। अर्थात यत् सर्वेषु एव सानुबन्धग्रहणेषु भूतपूर्वगतिः विज्ञायते, अर्थात यत्र यत्र अनुबन्धाः सन्ति तेषां सर्वेषां तत्र अनुबन्धत्वेन यद् ग्रहणं भवति तत् भूतपूर्वगतिम् आदाय प्रवर्तते। कथम्? अनिमित्तिकः हि अनुबन्धलोपः। अनुबन्धानां यः लोपः जायते तत्र किमपि निमित्तं कृत्य सः लोपः न प्रवर्तते। अतएव भाष्यकारः प्रतिपादयति यदा तत्र आगमाः आदेशाः प्रत्ययाः एते यदा भवन्ति तथा उपदेशस्य अनन्तरं शीघ्रमेव अनुबन्धानां लोपः जायते। तो उपदेशः एव तत्र निमित्तं वर्तते, अन्यत् किमपि निमित्तं नास्ति इति तात्पर्यं। तेन अत्र अनिमित्तिकः स हि अनुबन्धलोपः तावत्येव भवति, अर्थात् उपदेशकाले एव तेषां लोपः जायते, अनन्तरं तत्र आत्मं भविष्यति। भूतपूर्वगत्या तत्र पकारम् आदाय अदाप् इति निषेधः तत्र प्रवर्तते इति तात्पर्यम्। अथवा इत्यनेनापि तत्र एकां परिभाषां तत्र बोधयति भाष्यकारः, अथवा आचार्य प्रवृत्तिर्ज्ञापयति नानुबन्धकृतम् अनेजन्तत्वम्। अर्थात येषां मते तत्र अनुबन्धाः सन्त्येव तर्हि अनेजन्तत्वात् आत्मं न स्यात्, तेषां विषये तत्र इयं परिभाषा प्रवर्तते नानुबन्धकृतम् अनेजन्तत्वम्। अर्थात अनुबन्धकृतम् अनेजन्तत्वं न स्वीक्रियते। तेन अत्र स्यादेव यदयम् उदीचामागः व्यतिहारे, अत्र मागः इति तत्र ग्रहणं कृतं वर्तते।
इति मेघः सानुबन्धकः सात्वभूतस्य ग्रहणं करोति। तो उदीचां मांगो व्यतिहारे इति सूत्रे तत्र भाष्यकारेण मांग इति ग्रहणे मेघः इति सानुबन्धकस्य आत्वभूतस्य यत् ग्रहणं करोति तेन ज्ञायते यत् अथवा अन्यथा तत्र मांग मेघ इत्यस्य मांग इति स्वरूपं कथं स्यात्। गकारे सत्त्वे तत्र एजन्तत्वाभावात् आदेश उद्देश्य सूत्रेण अत्र आत्वमेव न स्यात्, तर्हि मांगः इति कथं रूपं स्यात्। किन्तु मांगः इति स्वरूपं मेघधातोः अत्र गृहीतं वर्तते इति कृत्वा अत्र ज्ञायते अनुबन्धकृतम् अनेजन्तत्वं न भवति। तर्हि अनुबन्धस्य सत्त्वेपि तत्र एजन्तत्वात् तत्र आत्वे सति मांग इति रूपं तत्र स्वीक्रियते। एवं रूपेण तत्र विचारः एतस्मिन् सूत्रे सञ्जातः। अत्र भूयान् विचारः दादाघदापि सूत्रे भगवता भाष्यकारेण विहितः वर्तते। पूर्वं तत्र भूसंज्ञायां प्रकृतिग्रहणं किमर्थं वर्तते तत्र षिदर्थविषये, अनन्तरं तत्र षिदर्थं विकृतार्थम् इति विषये तत्र चिन्तनं जातम्। अनन्तरं समानशब्दप्रतिषेधविषये तत्र चिन्तनं जातं। यत् समानशब्दप्रतिषेधः करणीयः तेन प्रणिधार्यते इत्यत्र कश्चन दोषः कथं न भवति। एवं रूपेण एतस्य सूत्रस्य व्याख्याने अनेकाः परिभाषाः अपि तत्र भाष्यकारेण दर्शिताः। यथा तत्र पूर्वं या परिभाषा अत्र दर्शिता वर्तते सा अस्ति तत्र तावत् लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणम् इति परिभाषा पूर्वम् अत्र स्मृता वर्तते भगवता भाष्यकारेण। अनन्तरं तत्र यदागम परिभाषा अत्र आगमः तद्गुणीभूता तद्ग्रहणेन गृह्यते एवं रूपेण इयं परिभाषा अत्र दर्शिता वर्तते। एवं अर्थवद्ग्रहणेन अनर्थकस्य ग्रहणम् इयं परिभाषा अत्र स्मृता वर्तते। अनन्तरमपि तत्र अपरा परिभाषा अत्र भवति तत्र तत्र अनेकान्ताः अनुबन्धाः, एकान्ताः अनुबन्धाः नानुबन्धकृतमनेजन्तत्वम्। तो एवं भूताः अनेकाः परिभाषा अत्र दर्शिताः सन्ति। अग्रे तत्र विचारः भवति अथवा दाप एव अयं न दैव इति, दैव इत्यस्ति इति तत्र कथयति। तत्र उच्यते कथम् अवदायति इति रूपं स्यात्। तदा उच्यते अवदायति इति रूपं यद् वर्तते तत्र वस्तुतः दा धातोः अत्र ष्यन् प्रत्ययः वर्तते, तेन अवदायति इति रूपं जायते। तो एवं भूतः विचारः एतस्मिन् सूत्रे सञ्जातः। यतो हि समयः तत्र पूर्णतां गच्छति, कानिचित् एव क्षणानि अवशिष्यन्ते। अग्रे तत्र आद्यन्तपदेकस्मिन् इति सूत्रस्य विचारः अग्रे भविष्यति। अतः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।